जानकीकान्तस्मरणं जय जय राम राम। श्रीसीतालक्ष्मणभरतशत्रुघ्नहनुमत्समेत श्रीरामचन्द्रपरब्रह्मणे नमः। सर्गः 12 श्लोका नंबर 1। अथ 12 सर्गः। सतस्य मध्ये भवनस्य संस्थितः लतागृहांश्चित्रगृहान् निशागृहान् जगाम सीतां प्रति दर्शनोत्सुकः न चैव तां पश्यति चारुदर्शनाम्। स चिन्तयामास ततो महाकपिः प्रियामपश्यन् रघुनन्दनस्य तां ध्रुवं न सीता ध्रियते यथा न मे विचिन्वतो दर्शनमेति मैथिली। सा राक्षसानां प्रवरेण जानकी स्वशीलसंरक्षणतत्परा सती अनेन नूनं प्रति दुष्टकर्मणा हता भवेदार्यपथे परे स्थिता। विरूपरूपा विकृता विवर्चसः महानना दीर्घविरूपदर्शनाः समीक्ष्यता राक्षसराजयोषितः भयाद्विनष्टा जनकेश्वरात्मजा। सीतामदृष्ट्वा ह्यनवाप्य पौरुषं विहृत्य कालं सह वानरैश्चिरम् न मेऽस्ति सुग्रीवसमीपगा गतिः सुतीक्ष्णदण्डो बलवांश्च वानरः। दृष्टमन्तःपुरं सर्वं दृष्टा रावणयोषितः न सीता दृश्यते साध्वी वृथा जातो मम श्रमः। किं नु मां वानराः सर्वे गतं वक्ष्यन्ति सङ्गताः गत्वा तत्र त्वया वीर किं कृतं तद्वदस्व नः। अदृष्ट्वा किं प्रवक्ष्यामि तामहं जनकात्मजां ध्रुवं प्रायमुपासिष्ये कालस्य व्यतिवर्तने। किं वा वक्ष्यति वृद्धश्च जाम्बवानङ्गदश्च सह गतं पारं समुद्रस्य वानराश्च समागताः। अनिर्वेदश्रियो मूलमनिर्वेदः परं सुखं भूयस्तत्र विचेष्यामि न यत्र विचयः कृतः। अनिर्वेदो हि सततं सर्वार्थेषु प्रवर्तकः करोति सफलं जन्तोः कर्म यच्च करोति सः। तस्मादनिर्वेदकरं यत्नं चेष्टेऽहमुत्तमम् अदृष्टांश्च विचेष्यामि देशान् रावणपालितान्। आपानशाला विचितास्तथा पुष्पगृहाणि च चित्रशालाश्च विचिता भूयः क्रीडागृहाणि च निष्कुटान्तररथ्याश्च विमानानि च सर्वशः इति सञ्चिन्त्य भूयोऽपि विचेतुमुपचक्रमे। भूमिगृहांश्चैत्यगृहान् गृहातिगृहकानपि उत्पतन्निपतंश्चापि तिष्ठन् गच्छन् पुनः क्वचेत्। अपवृण्वंश्च द्वाराणि कपाटान्यवघट्टयन् प्रविशन्निष्पतंश्चापि प्रपतन्नुत्पतन्निव। सर्वमप्यवकाशं स विचचार महाकपिः चतुरङ्गुलमात्रोऽपि नावकाशः स विद्यते। रावणान्तःपुरे तस्मिन् यं कपिर्न जगाम सः
प्राकारान्तरवीथ्यश्च वेदिकैश्चैत्यसंश्रयाः श्वभ्राश्च पुष्करिण्यश्च सर्वं तेनावलोकितम् राक्षस्यो विविधाकारा विरूपा विकृतास्तथा दृष्टा हनुमता तत्र न तु सा जनकात्मजा रूपेणा प्रतिमालोके परा विद्याधरस्त्रियः दृष्टा हनुमता तत्र न तु राघवनन्दिनी नागकन्यावरारोहाः पूर्णचन्द्रनिभाननाः दृष्टा हनुमता तत्र न तु सा जनकात्मजा प्रमथ्य राक्षसेन्द्रेण नागकन्या बलाद्धृताः दृष्टा हनुमता तत्र न सा जनकनन्दिनी सोपश्यंस्तां महाबाहुः पश्यंश्चान्यावरस्त्रियः विषसादमहाबाहुर्हनूमान्मारुतात्मजः उद्योगं वानरेन्द्राणां प्लवनं सागरस्य च व्यर्थं वीक्ष्यानिलसुतश्चिन्तां पुनरुपागतः अवतीर्य विमानाच्च हनूमान् मारुतात्मजः चिन्तामुपजगामाथ शोकोपहतचेतनः इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये सुन्दरकाण्डे 12 सर्गः जानकीकान्तस्मरणं जय जय राम राम।